ईपीजी पाठशालायाः कृते स्वागतं व्याहरामः। अहं राणी लक्ष्मीनरसिंहशास्त्री इति नाम्ना अस्मिन् संस्कृतविद्यापीठे व्याकरणविभागे आचार्यपदव्यां कार्यं कुर्वन्नस्मि। तिरुपतिस्थ राष्ट्रीयसंस्कृतविद्यापीठात् अयं कार्यक्रमः इदानीं प्रचलति। अहमिदानीं महाभाष्ये तृतीयाह्निके वृद्धिरादैः सूत्रविषये किञ्चित् व्याख्यानं कर्तुम् उत्साहामि। वृद्धिरादैः सूत्रे महाभाष्ये ये विषयाः प्रतिपादिताः वर्तन्ते तेषु प्रथमम् एकम् अंशं स्वीकृत्य इदानीं मया अत्र व्याख्यानं प्रस्तूयते। प्रथमतः वृद्धिरादैः सूत्रस्य को वा अर्थः इति विषयः अत्र निर्दिश्यते। अस्मिन् पाठ्यांशतत्त्वानि कानि भवन्ति इति चेत् प्रथमतः अत्र पदच्छेदस्य आवश्यकता, एवं पदच्छेदे मतभेदाः, कुत्वप्रसक्तिः, कुत्वाभावः, तद्भावित अतद्भावितपक्षविचारः, एवम् अन्ते तावत् सारांशः इति रूपेण एते षड् अंशाः अस्मिन् व्याख्याने मया अत्र प्रस्तूयन्ते। यो वेद वेदवदनं सदनं हि सम्यक् ब्राह्म्यास्स वेदमपि वेद किमन्यशास्त्रम् यस्मादतः प्रथमम् एतदधीत्य धीमान् शास्त्रान्तरेषु भवति श्रवणेऽधिकारी इति अभियुक्तोक्त्या व्याकरणशास्त्राध्ययनस्य षट्स्वपि बहुषु प्रयोजनेषु लौकिकव्यवहारे दोषरहितसाधुशब्दप्रयोग एव मुख्यं प्रयोजनम्। यद्यपि कालिदासादि महाकवीनां रघुवंशादि काव्यानां पठनेन, कादम्बर्यादि प्रौढगद्यकाव्यानाम् अध्ययनेन, रामायणे सुन्दरकाण्डादीनां पारायणेन, भगवद्गीतादीनां श्रवणेन च साधुशब्दज्ञानं सम्यक् जायते। तथापि महाभाष्योक्तरीत्या शास्त्रपूर्वके प्रयोगे एव अभ्युदयः सिद्ध्यतीति हेतोः पाणिनीयसूत्रानुसारं प्रक्रियां कृत्वा शब्दानां साधुत्वं सम्पाद्य तदनन्तरमेव तत्प्रयोगे प्रवर्तन्ते विद्वांसः। एवञ्च शब्दसाधुत्वनिर्णये पाणिनीयसूत्राणां तत्क्रमस्य च महत् योगदानं वर्तते। अस्माकं मनसि इदानीम् इयं जिज्ञासा जायते, पाणिन्याचार्येण कतिपयसूत्राणि विरचितानि? अष्टाध्यायीति नाम्ना पाणिनिविरचिते व्याकरणशास्त्रे 8 अध्यायाः, एकैकस्मिन् अध्याये 4 पादाः, एकैकस्मिन् पादे न्यूनातिन्यूनं 70 सूत्राणि, क्वचित् वाक्यं 70-100 सूत्राणि च वर्तन्ते। प्रथमतः सूत्रलक्षणं किमिति प्रश्ने एवमुच्यते, अल्पाक्षरमसन्दिग्धं सारवद्विश्वतोमुखं हस्तोभमनवद्यञ्च सूत्रं सूत्रविदो विदुः। एतानि च सूत्राणि षोडा विभक्तानि वैयाकरणैः। तानि च संज्ञा च परिभाषा च विधिर्नियम एव च अतिदेशोऽधिकारश्च षड्विधं सूत्रलक्षणम् इति। लघुनोपायेन बहूनि कार्याणि साधयितुं पाणिन्याचार्यः क्वचित् पूर्वाचार्यप्रणीताः तथा पूर्वव्याकरणप्रसिद्धाश्च संज्ञाः स्वीकृत्य स्वयं काश्चित् संज्ञाः नूतनाः अपि योजयित्वा शास्त्रस्य परिपुष्टिमानयत्। तथा स्वीये व्याकरणशास्त्राध्येतॄणां सर्वदा शुभान्यो भवन्तु, सर्वेषु कार्येषु अप्रतिहता गतिर्भवतु इति शुभकामनया पाणिन्याचार्यः शास्त्रारम्भं वृद्धिशब्दमुच्चार्य वृद्धिसंज्ञा विधानद्वारा अकार्षीत्। संज्ञा प्रयोजनानि इदानीं कानि कानि वर्तन्ते इति चेत्, लोके कस्याश्चिदपि व्यक्तेः आह्वानार्थं कार्यनिर्देशार्थं वा संज्ञाः क्रियन्ते। यथा चैत्रः, देवदत्तः, मैत्रः इत्यादीनि। शास्त्रेऽपि बहूनां वर्णानाम् उच्चारणे पौनःपुन्येन विधाने वा क्लेशो भवति इति हेतोः संज्ञाः क्रियन्ते। भाष्यकारोऽपि ब्रवीति लघ्वर्थं हि संज्ञाकरणम् इति। एताः संज्ञाः क्वचित् विशिष्य केषांचिद् वर्णानां क्रियन्ते, यथा
ऊर्ध्व संज्ञा, गुण संज्ञा, उपसर्ग संज्ञा, सर्वनाम संज्ञा इत्यादीनि। क्वचिच्च सामान्येन क्रियन्ते यथा अभ्यास संज्ञा, संहिता संज्ञा, संयोग संज्ञा, टीघूभादि संज्ञाश्च। प्रकृते प्रथमं संज्ञासूत्रमधिकृत्य अस्माभिः विचारः क्रियते। तत्र पाणिन्याचार्येण निर्दिष्टं प्रथमं सूत्रं वृद्धिरादैच् इति। एतत् संज्ञासूत्रम् आचार्य पारम्पर्योपदेश सिद्ध संज्ञाधिकारात् संज्ञेति लभ्यते। कथं ज्ञायते एतत् संज्ञासूत्रम् इति चेत् आचार्य परम्परा एव अत्र प्रमाणं भवति प्रथमतः। अनन्तरं महाभाष्यादीनां पठनेन ज्ञायते एतत् संज्ञासूत्रमिति। किन्तु प्रथमतः उपदेशसमये गुरुः ब्रवीति वृद्धिरादैच् सूत्रं संज्ञाशास्त्रम्। आकार ऐकार औकाराणां वृद्धिसंज्ञा विधीयते इति बोधयति। अतः वृद्धिशब्दस्य आदैच शब्दस्य च प्रथमान्तत्वात् सामानाधिकरण्यं पुरस्कृत्य आदैचः वृद्धिपदाभिन्नाः इति बोधो जायते। आ ऐ औ वर्णानां वृद्धिसंज्ञा विधीयते सूत्रार्थः। सूत्राणाम् अर्थनिर्णयार्थं प्रथमतः पदच्छेदः प्रदर्शनीयः। पदच्छेदः पदार्थोक्तिः, विग्रहो वाक्ययोजना, आक्षेपश्च समाधानं, व्याख्यानं षड्विधं मतम् इति अभियुक्तोक्तेः आदौ पदच्छेदस्य अनिवार्यत्वात् पदच्छेदः एव कर्तुं शक्यते। तत्र कथं पदच्छेदः? वृद्धिः आदैच् इति द्विपदात्मकं सूत्रमिदं कृतमनयोः साधुत्वम् इति भाष्यदर्शनात्। किन्तु अत्र केचन मतभेदाः दृश्यन्ते। भाष्यकारः तत्र सूत्रार्थनिर्णयसमये वृद्धिः आदैच् इति पदत्रयम् इति एकत्र वदति। कृतमनयोः साधुत्वम् इति भाष्येण अत्र वृद्धिः आदैच् इति विभागो वा इत्यपि अस्माकं सन्देहो जायते। तत्र ननु वृद्धिः आदैच् इति पदत्रयं भवतु इति चेत् तथा न। आदैचमुद्दिश्य वृद्धिसंज्ञा विधानात् उद्देश्यस्य अनेकत्वात् वृद्धिशब्दस्य आवृत्तिः वाक्यार्थबोधाय कर्तव्या स्यात्। द्वन्द्वे तु द्वन्द्वः नाम आच्च ऐच्च अनयोः समाहारः आदैच् इति द्वन्द्वे तु समाहारस्य एकस्य उद्देश्यस्य शब्दतः संभवात् आवृत्तिं विनापि संज्ञा सिद्ध्यति। अथवा आच्च ऐच्च आदैच् इति इतरयोर्योगद्वन्द्वः। तत्र द्वन्द्वसमासः चार्थे द्वन्द्वः इति सूत्रेण समुच्चय अन्वाचय इतरेतरयोग समाहाराः एतेषु चतुर्षु अर्थेषु द्वन्द्वसमासः विधीयते। तत्र अनयोः समाहार इतरेतरयोगयोः द्वयोरर्थयोरेव द्वन्द्वसमासः विधीयते। तत्र प्रामाण्यं शब्दसाधुत्वम् अनुसृत्य। प्रकृते तत्र आच्च ऐच्च आदैच् इति द्वन्द्वसमाहारः यदि क्रियते, यदि समाहारस्य एकस्य उद्देश्यस्य शब्दतः संभवात् आवृत्तिं विनापि संज्ञा सिद्ध्यति द्वन्द्वे तु समाहारस्य। अथवा आच्च ऐच्च आदैच् इति इतरेतरयोगद्वन्द्वः क्रियते चेत् इतरेतरयोगद्वन्द्वे समस्यमानपदार्थानां संख्या तत्र भासते। अतः द्विवचनं भवितव्यम्, आदैचौ इति भवितव्यम् इति चेत् सौत्रमेकवचनम्। अथवा सुपांसुलुक् इति औङः लुक् इति तत्त्वबोधिनीकारः वदति। यद्वा आच्च ऐच्च इति समाहारद्वन्द्वः। यदि समाहारद्वन्द्वः तर्हि द्वन्द्वात् चुदशहान्तात् समाहारे इति सूत्रेण टच् प्रत्ययः स्यात्, कर्तव्यः अवश्यं कर्तव्यः स्यात् इति चेत् तत्र अनेन सूत्रेण चुदशहान्तात्, चु नाम चवर्गः, दकारान्तः, हकारान्तः, शकारान्तः, चुदशहान्तात् समाहारे टच् प्रत्ययः विधीयते। तत्र यथा वाक्च त्वक्च वाक्त्वचम् इति। वाक् त्वक् त्वच् शब्दः चकारान्तः, अयं चवर्गान्तः, चुदशहान्तात् इति अत्र द्वन्द्वात् चुदशहान्तात् इति सूत्रेण वाक्त्वच् शब्दात् समासान्तः टच् प्रत्ययः क्रियते। अतः वाक्त्वचम् इति भवति।
प्रकृते एवमेव आच ऐच आदैच इति द्वन्द्वसमासः भवति चेत् तर्हि द्वन्द्वाच्युतशहान्तात् समाहारेट् सूत्रेण यः समासान्तप्रत्ययः विहितः सः अत्रापि कर्तव्यः इति सन्देहे अत्र समासान्तविधेः अनित्यत्वम् अङ्गीक्रियते। समासान्तविधेः अनित्यत्वं कथं स्यात् इति चेत् प्रत्ययरंश्वादयः इति सूत्रे अंश्वादिगणे राजनिशब्दपाठाल्लिङ्गात् तत्र अंश्वादि तत्र टच् प्रत्ययः समासान्तप्रत्ययः अनित्यः इत्युच्यते। अथवा यदि नाम प्रत्ययरंश्वादयः इति सूत्रेण समासान्तविधेः अनित्यत्वं कथं ज्ञायते इति चेत् तत्र राजाः सखिभ्यश्टचित् इति सूत्रेण टच् राजनिशब्दात् टच् प्रत्ययः विधीयते, समासान्ते टच् प्रत्ययः विधीयते। तत्र यदि राजनिशब्दात् टच् प्रत्ययः समासान्तः भवति चेत् तर्हि प्रत्ययरंश्वादयस्तत्पुरुषेट् सूत्रेण पुनः किमर्थं तत्र विधानं व्यर्थं भवति। अतः राजाः सखिभ्यश्टचित् इति टचा सिद्धे राजनिशब्दपाठो व्यर्थः भवति। यद्वा हरदत्तमतानुरोधेन वृद्धिः आत् ऐचिति पदत्रयम्। तत्र पस्पशायां भाष्ये वृद्धिः आत् ऐचिति पदविभागदर्शनात्। अत्र पक्षे वृद्धिशब्दः तन्त्रेण आवृत्त्या वा योजनीयः। अस्मिन् पक्षे कृतमनयोः साधुत्वम् इति भाष्ये खण्डयोः इत्यर्थकम्। नागेशाभिप्रायस्तु न केवलं चर्चापदानि वृद्धिः आत् ऐचिति पस्पशाह्निकस्थभाष्ये साक्षात् उक्तत्वेन त्रिपदं सूत्रमिदम्। यद्यपि आदैचिति समस्तपदत्वात् पदत्वाङ्गीकारेऽपि न दोषः। समाहारद्वन्द्वे समासान्तविधेः अनित्यत्वात् इतरेतर योगद्वन्द्वे सुपां सुलुकिति सुपः लुक्सिद्धेः। तथापि शङ्कासमाधानयोः करणस्य भाष्यकारशैलीसिद्धतया प्रकृते तदकरणात् पदत्रये एव भाष्यतात्पर्यमिति सम्भाव्यते। अन्यथा कुत्वं कस्मान्न भवति इति कुत्वादिशङ्का परिहाराविव समासान्तादिशङ्का परिहारौ कर्तव्यौ स्याताम्। कृतमनयोः साधुत्वमिति भाष्यन्तु उद्देश्य विधेयभावेन खण्डयोः इत्यर्थपरतया योजनीयम्। सूत्रे आतिथि तप्रकरणेन दीर्घाकारो गृह्यते। तथा ऐजिति प्रत्याहारेण ऐ औ वर्णौ गृह्येते। तत्र वृद्धिरादैट् सूत्रे आतिथि नाम आकारः। यद्यपि अयम् आकारः तत्र केवलं माहेश्वरसूत्रेषु ऐवुण् ऋलुक् एवोङ् ऐऔचिति ऐवुण् इति आ ईवु वर्णाः एव ह्रस्वाः निर्दिष्टाः। तर्हि ह्रस्वाः एव निर्दिष्टाश्चेत् कथम् आकारस्य ग्रहणम् इति चेत् अकारेण 18 सवर्णानां ग्रहणं भवति इति अनुदित्सवर्णस्य च प्रत्ययः इति सूत्रेण उच्यते। तत्र अकारे ह्रस्वदीर्घप्लुतभेदाः वर्तन्ते। पुनः ह्रस्वे उदात्त अनुदात्त स्वरितभेदाः, पुनः अनुनासिक अननुनासिकभेदाः। एवम् एकैकस्मिन् ह्रस्व अकारे षट् भेदाः, दीर्घ आकारे षट् भेदाः, प्लुत आकारे षट् भेदाः, आहत्य 18 भेदाः वर्तन्ते। तत्र दीर्घ आकारस्य वृद्धिसंज्ञा इदानीं प्रकृतसूत्रेण विधीयते। एवमेव वृद्धिः आदैच् इति ऐजिति प्रत्याहारः। प्रत्याहाराः आदिरन्त्येन सहेता इति सूत्रेण सिद्ध्यन्ति। तत्र ऐचित्यत्र यः चकारः अयम् ऐऔचिति सूत्रे विद्यमानः इत्संज्ञा वर्णः। हलन्त्यमिति सूत्रेण अस्य चकारस्य इत्संज्ञा भवति। अतः आदिरन्त्येन सहेता इति सूत्रसहकारेण एवोङ् ऐऔचित्यत्र ऐकारेण अस्य चकारस्य प्रत्याहारः भवति। तेन ऐजिति प्रत्याहारः सिद्ध्यति। अस्मिन् ऐजिति प्रत्याहारे के वर्णाः भवन्ति इति चेत् केवलं 2 वर्णौ एव, ऐकार औकारौ। एवञ्च आकार ऐकार औकारौ एते 3 वर्णाः अत्र वृद्धिसंज्ञकाः भवन्ति इति सूत्रार्थः सिद्ध्यति। तपरस्तत्कालस्य इति सूत्रसहकारेण ऐ औ अवर्णयोः विषये तावत् दीर्घ ऐकार दीर्घ औकारौ एव गृह्यन्ते।
तत्र नाम ऐकारे षड्भेदाः औकारे षड्भेदाः एते एव गृह्यन्ते। आदित्यत्र यः तप्रकरणं वर्तते, यत् तप्रकरणं वर्तते तेन तप्रकरणेन दीर्घे षट्भेदाः गृह्यन्ते। एवञ्च दीर्घे षड्भेदानां तथा ऐ औ वर्णयोः विषये दीर्घे षट् भेदानां च अत्र वृद्धिसंज्ञा भवति। किन्तु सामान्यरूपेण आ ऐ औ एतेषां वर्णानां वृद्धिसंज्ञा भवति, सूत्रार्थः अत्र अस्माभिः निर्दिश्यते। किन्तु इदानीम् एकः पुनः सन्देहः जायते, वृद्धिरादैचिति सूत्रे ऐचिति शब्दे चकारस्य चोः कुः इति सूत्रेण कुत्वं कस्मान्न भवति इति सन्देहो जायते, इति शंका जायते। चोः कुः इति सूत्रस्य चवर्गस्य कवर्गस्यात् झलि पदान्ते च इति सूत्रार्थः। यथा जलमुक् शब्दः वर्तते, जलमुक् जलमुचो जलमुचः इति जलमुक् शब्दस्य रूपाणि उच्यन्ते। तत्र वस्तुतः जलमुच् इति चकारान्तः शब्दः। जलमुच् शब्दात् प्रथमा विभक्तौ एकवचने सुप्रत्यये जलमुच् सु इति स्थिते तत्र चकारस्य हल्ङ्याभ्यो दीर्घात् इति सूत्रेण लोपे जलमुच् इति भवति। तथापि अस्य सुप्तिङन्तं पदमिति सूत्रेण पदसंज्ञा अस्ति। यदा पदसंज्ञा तदानीं चोः कुः इति सूत्रेण चवर्गस्य कवर्गः स्यात्। जलमुच् शब्दे अन्त्ये यः चकारः वर्तते तस्य चकारस्य कवर्गः भवति, ककारः भवति। कदा झलि पदान्ते च, झल् वर्णे परे अथवा पदान्ते परे। अयं चकारः पदान्ते वर्तते इति हेतोः अस्य चवर्गस्य चकारस्य स्थाने कवर्ग प्रथमवर्णः ककारः भवति। एवञ्च जलमुक् इति रूपं तत्र जायते। एवं वाच्य शब्दस्य वाक् वाचौ वाचः इति रूपाणि भवन्ति। वाच्य शब्दः चकारान्त स्त्रीलिङ्गः, तस्मादपि प्रथमा विभक्तौ एकवचने सुप्रत्यये कृते वाच् सु इति स्थिते तस्य चकारस्य हल्ङ्याभ्यो दीर्घात् सूत्रेण लोपे कृतेपि सुप्तिङन्तं पदमिति सूत्रेण पदसंज्ञा वर्तते। अतः तया पदसंज्ञया अत्र चोः कुः इति सूत्रेण वाच्य शब्दे चकारस्य ककारः क्रियते। अतः वाक् इति रूपं सिद्ध्यति। एवमेव प्रकृते ऐचित्यत्रापि चकारस्य चोः कुः इति सूत्रेण कुत्वं कर्तव्यं भवति। एवञ्च चकारस्य आदैचित्यत्र चकारस्य ककारे कृते ऐक् इति भविष्यति खलु इति प्रश्नः आगच्छति। सवार्तिकसूत्रव्याख्यार्थे प्रवृत्तस्य भगवतः पतञ्जलेः मुख्यं तात्पर्यं सूत्रव्याख्याने एवेति ध्वनयितुमेव एतद्विचारारम्भः। तदा एवं समाधीयते, अत्र चोः कुः इति सूत्रेण चकारस्य ककारं कर्तुं पदसंज्ञा अपेक्षिता भवति। पदसंज्ञाविधायकानि सूत्राणि तत्र सुप्तिङन्तं पदम् इत्येकं सूत्रं वर्तते। एवमेव स्वादिश्वसर्वनामस्थाने इति सूत्रेण पदसंज्ञा विधीयते। एवं यजिभम् इति सूत्रेण भसंज्ञापि अनन्तरं विधीयते। तत्र वस्तुतः पदसंज्ञा वर्तते चेदेव कुत्वं प्रवर्तते। अत्र सुप्तिङन्तं पदमिति सूत्रेण पदसंज्ञा प्रवर्तते इति हेतोः कुत्वं कथं न प्रवर्तते इति आशंका जायते। कुत्वसिद्ध्यर्थं पदत्वम् आवश्यकं, किन्तु तच्च पदत्वम् अत्र आदैच शब्दे चकारस्य नास्ति। अतः अत्र कुत्वस्य प्राप्तिर्नास्ति इति समाधानम् उच्यते। तर्हि सुप्तिङन्तमिति सूत्रेण यत् प्रवृत्ता पदसंज्ञा सा न भवति चेत् तर्हि अत्र का संज्ञा वर्तते इति सन्देहो जायते। तदानीम् अयस्मयादीनि छन्दसि इति सूत्रेण भसंज्ञा प्रवर्तते। यचिभम् इति सूत्रेण यद्यपि भसंज्ञा विधीयते तदनन्तरम् अयस्मयादीनि छन्दसि इति सूत्रेण अपि भसंज्ञा विधीयते। तत्र भसंज्ञा प्रवर्तते वा उत पदसंज्ञा प्रवर्तते वा इति सन्देहो जायते। यतः सुप्तिङन्तं पदम् इति सूत्रेण पदसंज्ञा यथा प्रवर्तते तद्वत् भसंज्ञापि प्रवर्तते एव। तर्हि भसंज्ञा प्रवर्तते, अयस्मयादीनि छन्दसि इति भसंज्ञा प्रवर्तते चेत् तर्हि पूर्वप्रवृत्तपदसंज्ञा अपि वर्तते वा, विशेषतया भसंज्ञा प्रवर्तते वा, संज्ञाद्वय समावेशो वा उत एका एव संज्ञा वा इति सन्देहो जायते। इति चेत् अत्र
विशेषेण सामान्यस्य बाधः उच्यते। नाम सामान्यरूपेण सूत्रद्वयेन पदसंज्ञा विधीयते। एकं सूत्रं भवति सुप्तिङन्तं पदं, सुबन्तं तिङन्तं च पदसंज्ञं स्यात् इति अस्य सूत्रस्य अर्थः। अनेन सूत्रेण यत्र सुप्रत्ययः क्रियते तदनन्तरं तस्य प्रत्ययस्य लोपे कृतेपि तत्र प्रत्ययलोपे प्रत्ययलक्षणमिति सूत्रम् अनुसृत्य तत्र लुप्तस्य प्रत्ययस्य पुनः तत्र प्रत्ययलक्षणेन पदसंज्ञा प्रवर्तते। एवमेव पदसंज्ञा अन्येनापि सूत्रेण विधीयते, स्वादिश्वसर्वनामस्थाने इति सूत्रेण। तत्र सु औ जस् अम् औट् एतेषां पञ्चानां प्रत्ययानां सर्वनामस्थान संज्ञा विधीयते सुडनपुंसकस्य इति सूत्रेण। तदनन्तरं शस्प्रत्ययात् द्वितीया बहुवचने शस्प्रत्ययादारभ्य विद्यमानानां प्रत्ययानां पदसंज्ञा सामान्यरूपेण विधीयते स्वादिषु असर्वनामस्थाने इति। एतेषु प्रत्ययेषु परेषु पूर्वस्य पदसंज्ञा प्रवर्तते इति सूत्रार्थः उच्यते। तदनन्तर सूत्रं भवति यचिभम् इति सूत्रेण। तत्र कप्रत्ययावधिषु यजादिषु अजादिषु प्रत्ययेषु भसंज्ञा विधीयते। एवञ्च सामान्यरूपेण पदसंज्ञां विधाय प्रत्यये सामान्ये परे पूर्वस्य पदसंज्ञां विधाय तदनन्तरम् अजादिप्रत्यये परे पूर्वस्य भसंज्ञा विधीयते। तर्हि पूर्वप्रवृत्तपदसंज्ञा अनन्तरं भसंज्ञा उभयं प्रवर्तते वा इति चेत् संज्ञाद्वयसमावेशः अत्र कर्तुं न शक्यते। कुतः? आकडारादेका संज्ञा इति नियमः वर्तते। कडाराः कर्मधारये इति सूत्रपर्यन्तम् आकडारात् सूत्रात् प्राक् संज्ञाद्वयस्य समावेशः नास्ति। या संज्ञा सामान्यशास्त्रेण विधीयते तां संज्ञां प्रबाध्य विशेषरूपेण विहिता एव संज्ञा प्रवर्तते इति तत्र नियमः क्रियते। अयस्मयादीनि छन्दसि सूत्रेणापि भसंज्ञा एव विधीयते। इदानीं सामान्यरूपेण या संज्ञा सुप्तिगन्तमिति सूत्रेण प्रवर्तते तां संज्ञां प्रबाध्य विशेषविहितत्वात् इयमेव संज्ञा भसंज्ञा एव प्रवर्तते। अतः तत्र संज्ञाद्वय समावेशः यद्यपि वक्तुं शक्यते किन्तु नियमसूत्रं वर्तते। आकडारात् एका संज्ञा इति सूत्रं। कडाराः कर्मधारये इत्यतः प्राक् एका एव संज्ञा प्रवर्तते। तत्र सामान्यप्राप्तां संज्ञां प्रबाध्य विशेषविहितायाः संज्ञायाः प्राप्तेः एव अंगीकारः कर्तव्यः इत्युच्यते। तर्हि ननु छन्दस्य तत्र अयस्मयादीनि छन्दसि सूत्रे छन्दसि इति वर्तते। एवञ्च अनेन सूत्रेण प्रवृत्ता या संज्ञा सा छन्दस्येव प्रवर्तते। एतच्च लौकिकं सूत्रं भवति, माहेश्वरसूत्रं भवति। अतः अस्मिन् माहेश्वरसूत्रे अत्र कथं वा अस्य सूत्रस्य अप्राप्तिः नाम भसंज्ञा कथं वा प्रवर्तते यत्र कुत्वं कथं न प्रवर्तते इति सन्देहो पुनः जायते। ननु छन्दस्येव खलु संज्ञा भसंज्ञा विधानं। छन्दो नाम वेदः, नेदं छन्दः किन्तु शास्त्रम् इति चेत् न। पदपदार्थबोधनद्वारा वेदोपकरणत्वात् मुखं व्याकरणं स्मृतम् इत्यादिना अङ्गत्वनिरूपणात् प्रधानञ्च षट्स्वङ्गेषु व्याकरणम् इति पस्पशायां भाष्योक्तेश्च छन्दोवत् सूत्राणि भवन्ति इत्यतिदेशात् सूत्रेषु छन्दः कार्यप्रवृत्तिः वर्तते। अतः अत्र वस्तुतः एतत् सामान्यं शास्त्रीयमेव सूत्रं भवति, तथापि छन्दोवत् सूत्राणि भवन्ति इत्यतिदेशेन एतेषु छन्दस्त्वम् आरोप्य सूत्रेषु पदसंज्ञां प्रबाध्य भसंज्ञयो प्रवर्तते। अतः पदसंज्ञायाः अविद्यमानत्वात् अत्र कुत्वस्य प्राप्तिर्नास्ति। अतः वृद्धिरादै चित्यव सूत्रं समीचीनम् इति निर्णयः क्रियते। तर्हि पुनः शंका जायते, ननु यदि भसंज्ञा तर्हि कुत्वं नास्ति इति भवद्भिः उच्यते, किन्तु प्राचीनपाठः संहितापाठः इति प्रथमतः वर्तते इति वदन्ति विद्वांसः। यदि संहितापाठः भवति तर्हि वृद्धिरादै जदेङ्गुणः इत्यावन् रूपेण वेदवत्
संहितापाठसमये वृद्धिरादैजदेङ्गुणः इत्यत्र जकारं कृत्वा पाठः उच्यते, किन्तु यदा पदविभागः क्रियते तदानीं वृद्धिरादैच् अदेङ्गुणः इत्युच्यते। यदि वृद्धिरादैच् अदेङ्गुणः इत्यत्र वृद्धिरादैच् शब्दे चकारस्य पदत्वं नास्ति तर्हि संहितापाठे तत्र चकारस्य स्थाने कुत्वेन गकारं कृत्वा पुनः तत्र जलां जशोन्ते जस्त्वेन वृद्धिरादैज् इति कथं भवति? अतः तत्र क्रमः प्रथमतः वृद्धिरादैच् इति वर्तते, तस्य जलां जशोन्ते सूत्रेण जस्त्वं प्रवर्तते, तर्हि तत्र गकारः भवति, अनन्तरं चोःकुहिट् सूत्रेण कुत्वं भवति। एवञ्च वृद्धिरादैजदेङ्गुणः इत्यत्र यदि पदत्वमेव नास्ति तर्हि चोःकुहिट् सूत्रेण गकारस्य जकारः कथं प्रवर्तते इति सन्देहो जायते। एवञ्च वृद्धिरादैजदेङ्गुणः इति संहितापाठे जस्तोऽपि न प्राप्नोति, झलां जशोन्ते इति सूत्रेण पदान्ते विद्यमान झलामेव जस्तविधानात्। अत्र पदसंज्ञां प्रबाध्य भसंज्ञायां प्रवृत्तायां पदसंज्ञायाः अभावात् कथं वृद्धिरादैच् इति निर्देशः भवति इति चेत् तथा न। अत्र उभयसंज्ञान्यपि छन्दांसि दृश्यन्ते इति संज्ञाद्वयहेतुककार्यदर्शनेन तद्वत् कल्पना भवति। तद्यथा ससुष्ठुभास रुक्वता गणेन, अत्र रुक्वता इत्यत्र ऋच् प्लस् वत् इति स्थिते रुचित्यत्र चकारस्य पदत्वात् कुत्वं भवति, ऋक्वता इति भवति। तथा भत्वात् जस्त्वाभावश्च भवति। एवं तत्र यथा उभयकार्यमपि दृश्यते एवम् इहापि पदत्वात् संहितापाठे जस्त्वं प्रवर्तते, भत्वात् ऐज् इत्यत्र कुत्वं च न भवति। एवञ्च वृद्धिरादैच् इत्येव सूत्रे अत्र पदसंज्ञायाः अभावात् चोःकुहित् सूत्रेण कुत्वं नास्ति, किन्तु संहितापाठे तावत् तत्र पदसंज्ञा प्रवर्तते, कुत्वं प्रवर्तते, वृद्धिरादैजदेङ्गुणः इति उभयमपि व्यस्ते वृद्धिरादैच् इति सूत्रमपि साधु भवति, संहितापाठे कुत्वेन वृद्धिरादैजदेङ्गुणः इति पाठः अपि साधुः भवति इत्यावन् रूपेण भाष्यकारेण तत्र निर्णयः कृतः। अनन्तरम् अत्र तद्भावित अदद्भावित पक्षविचारः भाष्यकारेण कृतः। तर्हि तद्भावितः नाम कः, अतद्भावितः नाम कः इति चेत् तद्भावितः इत्यस्य तद्भावित इति शब्दस्य तेन वृद्धिशब्देन भावितः विहितः यः आकार ऐकार औकार रूपः वर्णः सः इत्यर्थः। एवम् अतद्भावितः इत्यस्य श्रूयमाणः आकार ऐकार औकार रूपः सामान्यः सर्वोऽपि वर्णः इत्यर्थः। अत्र बहुभिः सूत्रैः वृद्धिः विधीयते। यथा अचोयिणिति इति सूत्रेण अन्त्यस्य अचः वृद्धि विधीयते। यथा सखी शब्दस्य द्योचने औकारे सखी प्लस् औ प्रातिपदिकं भवति सखी, तथापि औ प्रत्यये परे तत्र सख्युरसम्बुद्धौ इति सूत्रेण तत्र निद्वद्भावः विहितः। अनन्तरं निद्वद्भावेन अचोयिणिति इति सूत्रेण सखी शब्दे अन्त्यस्य इकारस्य वृद्धिः ऐकारः विधीयते। एवञ्च अत्र विद्यमानवर्णस्य अचोयिणिति सूत्रेण ऐकारः वर्णः विधीयते इति अयं तद्भावितः। नाम तेन वृद्धिशब्देन भावितः विहितः यः ऐकारः सः तद्भावितः। एवमेव पच् धातोः लिट् उत्तमपुरुषे अथवा प्रथम पुरुषे वा एकवचने पपाच पेचतुः पेचुः इति रूपाणि भवन्ति। तत्र पच् धातोः लिटि तिपि नलि पच् आइत्यवस्थायाम् अत उपधायाः इति सूत्रेण उपधावृद्धिर्विधीयते। एवञ्च पच् इत्यत्र यः वस्तुतः उपधाभूतः ह्रस्व अकारः तस्य अकारस्य वृद्धिः आकारः विधीयते। एवञ्च अयमपि वृद्धिशब्देन अत्र अकारस्य स्थाने वृद्धिः आकारः विधीयते इति अयमपि तद्भावितः आकारः। एवमेव
औकारः ग्लुचुकायनस्य ग्लुचुकस्यापत्यम् इत्यर्थे ग्लुचुकशब्दे यः उकारः ग्लौचुकायनः तत्र उकारस्य स्थाने औकारः तद्धिते श्वचामादेः इति सूत्रेण उकारस्य स्थाने औकारः विधीयते। एवञ्च यत्र तत्तत् सूत्रैः अकारस्य वा इकारस्य वा उकारस्य वा एतेषां वर्णानाम् एवमेव अन्येषां वर्णानां यत्र यत्र आकार ऐकार औकाराः विधीयन्ते एतेषां सर्वेषामपि तद्भाविताः तेन वृद्धिशब्देन भाविताः वर्णाः तद्भाविताः इति। एवञ्च यत्र आकार ऐकार औकार रूप वर्ण विधानं क्रियते अत्र तेषामेव वृद्धिसंज्ञा प्रवर्तते वा वृद्धिरादेः सूत्रेण वृद्धिसंज्ञा क्रियते। इयं च वृद्धिसंज्ञा वृद्धिशब्देन विहितानां भावितानामेव क्रियते वा अथवा सामान्यरूपेण ये आकार ऐकार औकाराः विद्यन्ते तेषां वृद्धिसंज्ञा प्रवर्तते वा इति सन्देहः जायते। अतद्भावितः इत्यस्य श्रूयमाण आकार ऐकार औकार रूपः सामान्यः सर्वोऽपि वर्णः ग्राह्यः इति अतद्भावितपक्षः इत्यस्य अर्थः। एवञ्च अस्मिन् सूत्रे तद्भावितग्रहणं भवति अथवा अर्थात् वृद्धिशब्देन भावितानां विहितानां वृद्धिरित्येवं ये आकार ऐकार औकाराः भाव्यन्ते तेषां ग्रहणम् अथवा आदैच् मात्रस्य तत् प्रयोगेषु सामान्यरूपेण श्रूयमाणानां वर्णानां वृद्धिसंज्ञा प्रवर्तते इति प्रश्नः जायते। यतः उभयथा शास्त्रे दर्शनात् पक्षद्वयेपि दोषसम्भवात् अत्र सन्देहस्य अवकाशः वर्तते। तत्र प्रथमञ्च इदानीम् अस्माकं पुरतः तद्भावितपक्षः एकः अतद्भावितपक्षः एकः इति पक्षद्वयस्य प्राप्तिः वर्तते। अत्र प्रथमतः यदि तद्भावितपक्षं स्वीकुर्मः तत्र के दोषाः सम्भवन्ति इति विचारः अपि भाष्यकारेण आह्निके कृतः वर्तते। तत्र तद्भावितपक्षे एते दोषाः सम्भवन्ति। शालीयः मालीयः इत्यत्र शाला माला शब्दयोः आकारस्य स्वतःसिद्धत्वात् न केनापि सूत्रेण अविहितत्वात् वृद्धलक्षणः वृद्धाच्छः इति छप्रत्ययः न भवति। यतः तत्र वृद्धाच्छः इति सूत्रम् एतत् अनेन सूत्रेण वृद्धं यत् प्रातिपदिकं तस्मात् शेषार्थे भवाद्यर्थेषु छप्रत्ययः विहितः। वृद्धसंज्ञा केन सूत्रेण प्रवर्तते इति चेत् वृद्ध्रियस्याचामादिस्तद्वृद्धम् इति सूत्रेण यस्य अचाम् आदिः वृद्धिः भवति वृद्धिसंज्ञकः भवति तस्य वृद्धसंज्ञा विधीयते। एवञ्च अनेन सूत्रेण यस्य शब्दस्य अचाम् आदिः वृद्धिर्भवति तस्य वृद्धसंज्ञा विधीयते। प्रकृते शाला माला अनयोः शब्दयोः यः आदिः अच आकारः अयं तु स्वतःसिद्धः न केनापि विहितः इति हेतोः अस्मात् शालाशब्दात् मालाशब्दाच्च शालायां भवः मालायां भवः इत्यर्थे वृद्धाच्छः इति छप्रत्ययः न प्राप्नोति। यदि छप्रत्ययः प्रवर्तेत तस्य छप्रत्ययस्य आयनीयनीयः पठकचगां प्रत्ययादीनामिति सूत्रेण छस्य स्थाने ईयादेशः भवति अनन्तरं शालीयः मालीयः इति रूपं सिद्ध्यति। किन्तु इदानीं यदि तद्भावित आकारस्यैव ग्रहणं वृद्धिशब्देन इत्युच्यते चेत् अत्र विद्यमानः शाला माला शब्दयोर्विद्यमानः आकारः स्वतःसिद्धः भवति इति हेतोः वृद्धिसंज्ञास्य न भविष्यति। यदि वृद्धिसंज्ञा नास्ति वृद्धिर्यस्याचामादिस्तद्वृद्धमिति वृद्धसंज्ञा नास्ति वृद्धसंज्ञायाः अभावे वृद्धाच्छः इति छप्रत्ययः अपि न भवति तथा च शालीयः मालीयः इति रूपं न सिद्ध्यति इति अयं प्रथमः दोषः प्रदर्शितः। एवमेव आम्रमयं शालमयम् इत्यत्र च आकारस्य वृद्धत्वाभावात् नित्यं वृद्धशरादिभ्यः इति मयट् न प्राप्नोति। अनेनापि सूत्रेण आम्रशब्दात् तथा शालाशब्दाच्च विकारार्थे नित्यं वृद्धशरादिभ्यः इति सूत्रेण मयट् प्रत्यय
प्रत्ययः विहितः। अत्रापि यदि आम्रशब्दः स्वतःसिद्ध आम्रशब्दे विद्यमानः आकारः यदि स्वतःसिद्धः भवति चेत् स्वतःसिद्धानां वृद्धिसंज्ञायाः अभावात् अत्र वृद्धिसंज्ञा नास्ति इति कृत्वा नित्यं वृद्धशरादिभ्यः इति सूत्रेण अत्र मयट् प्रत्ययः अपि न प्राप्नोति। तत्र हेतुः कः? अस्य वृद्धसंज्ञा नास्ति इति। एवमेव आम्रगुप्तायनिः शालगुप्तायनिः इत्यत्रापि आकारस्य ऊर्ध्वसंज्ञायाः अभावात् उदीचां वृद्धादगोत्रात् इति सूत्रेण फी प्रत्ययश्च न सिद्ध्यति। आम्रगुप्तायनिः इत्यत्र आम्रगुप्तस्य अपत्यम् यं शालगुप्तस्य अपत्यम् इत्यर्थे आम्रगुप्तशब्दे यः आकारः अयं स्वतःसिद्धः, यं शालगुप्तशब्दे विद्यमानः अपि आकारः स्वतःसिद्धः। अत्र उदीचां वृद्धादगोत्रात् इति सूत्रेण केवलम् अपत्यार्थे गोत्रभिन्नार्थे उदीचां उदग्देशस्थानां मते ऊर्ध्वसंज्ञकात् प्रातिपदिकात् तत्र फी प्रत्ययः विहितः। अयञ्च फी प्रत्ययः इदानीम् आम्रगुप्तशब्दात् न प्राप्नोति। कारणं भवति तत्र आम्रशब्दे विद्यमानस्य आकारस्य स्वतःसिद्धत्वात् ऊर्ध्वसंज्ञा नास्ति, ऊर्ध्वसंज्ञायाः अभावात् ऊर्ध्वसंज्ञा नास्ति, ऊर्ध्वसंज्ञायाः अभावात् उदीचां वृद्धादगोत्रात् इति सूत्रेण फी प्रत्ययोऽपि न सिद्ध्यति। एवञ्च आम्रगुप्तायनिः शालगुप्तायनिः इत्यत्र इति रूपाणि नैव सिद्ध्यन्ति, अत्र फी प्रत्ययः न प्राप्नोति। एवञ्च दोषत्रयमत्र प्रदर्शितं भाष्यकारेण। प्रथमः दोषः शालीयः मालीयः इत्यत्र वृद्धाच्छा इति सूत्रेण छ प्रत्ययः न प्राप्नोति। एवम् आम्रमयं शालमयम् इत्यत्र नित्यं वृद्धशरादिभ्यः इति मयट् प्रत्ययः न प्राप्नोति। एवम् आम्रगुप्तायनिः शालगुप्तायनिः इत्यत्र उदीचां वृद्धादगोत्रात् सूत्रेण फी प्रत्ययः न सिद्ध्यति। एतेषु त्रिष्वपि उदाहरणेषु तत्र आकारस्य स्वतःसिद्धत्वात् वृद्धिसंज्ञायाः अभावात् अस्माभिः तद्भावितपक्षः स्वीकृतः इति हेतोः ये वृद्धिशब्देन विहिताः आकार इकार औकाराः तेषामेव वृद्धिसंज्ञा प्रवर्तते इति कथनेन एतेषु उदाहरणेषु अत्र विद्यमान आकारः स्वतःसिद्धः भवति इति हेतोः वृद्धिसंज्ञा न प्राप्नोति। एवञ्च एतानि रूपाणि नैव सिद्ध्यन्ति इति एतेषु उदाहरणेषु दोषः भाष्यकारेण प्रदर्शितः। तर्हि तद्भावितपक्षे दोषाः वर्तन्ते चेत् तं पक्षं परित्यज्य अतद्भावितपक्षमेव स्वीकुर्मः। अतद्भावितपक्षः इत्यस्य स्वतःसिद्धाः ये आकार ऐकार औकाराः वर्तन्ते तेषां सर्वेषामपि वृद्धिसंज्ञा भवति। एवञ्च वृद्धिरादेः सूत्रेण तत्र तत्र प्रातिपदिकेषु श्रूयमाणाः ये आकार ऐकार औकाराः वर्तन्ते तेषां सर्वेषामपि वृद्धिसंज्ञा प्रवर्तते। एवञ्च इदानीं पूर्वोक्ताः ये दोषाः तत्र दोषवारणं भवति। यतः शाला माला इत्यादिषु वा अथवा आम्रगुप्ता तथा आम्रमयं शालमयम् इत्यत्र वा आम्रगुप्तायनिः शालगुप्तायनिः इत्यत्र वा श्रूयमाणः आकारः स्वतःसिद्धः भवति इति हेतोः तत्र वृद्धिसंज्ञा प्रवर्तते, तानि च रूपाणि तत्र सिद्ध्यन्ति। किन्तु अतद्भावितपक्षे पुनः अन्ये केचन दोषाः सम्भवन्ति इति भाष्यकारेण प्रदर्शिताः। तत्र आदैच् मात्रस्य वृद्धसंज्ञा इत्युच्यते चेत् सर्वो भासः सर्वभासः इत्यत्र उत्तरपदवृद्धौ सर्वञ्च इति सूत्रेण पूर्वपदान्तोदात्तस्वरः प्राप्नोति इत्येकः दोषः प्रदर्शितः। एवं तावती भार्या यस्य सः तावद्भार्यः, यावती भार्या यस्य सः यावद्भार्यः इत्यत्र वृद्धिनिमित्तस्य च तद्धितस्य रक्तविकारे इति पुंवद्भावप्रतिषेधः प्राप्नोति इति अत्र दोषः प्रदर्शितः। एवम् उभयोर्पक्षयोः दोषः वर्तते। तर्हि आदैच् मात्रस्य ग्रहणपक्षे पूर्वपक्षे दोषः प्रदर्शितः, दोषवारणं जातं। तर्हि अतद्भावितपक्षे तु एते दोषाः सम्भवन्ति। यदि आदैच् मात्रस्य भवति सर्वभासः सर्वभातः इत्यत्र अन्तोदात्तस्वरः प्राप्नोति। एवं तावती भार्यास्य सः तावद्भार्यः इत्यत्र पुंवद्भावप्रतिषेधः प्राप्नोति इति दोषः पुनः प्रदर्शितः। तर्हि दोषवारणं कथं कर्तुं शक्यते इति चेत् तत्र प्रथमदोषे उत्तरपदवृद्धौ सर्वञ्च इति सूत्रे उत्तरपदवृद्धौ इति पदस्य उत्तरपदस्य वृद्धिः उत्तरपदवृद्धिः इति विग्रहः नैवोच्यते, किन्तु उत्तरपदस्य इत्येवं प्रकृत्या वृद्धिः तद्वत्युत्तरपदे इत्येवमेतद् विज्ञायते।
अवश्यञ्च एतदेवं विज्ञेयं तद्भावितग्रहणे सत्यपिह प्रसज्यते सर्वः कारकः सर्वकारकः इति। एवं यावद्भार्यः तावद्भार्यः इत्यत्रापि वृद्धिनिमित्तस्य च तद्धितस्य रक्तविकारेट् सूत्रे वृद्धिनिमित्तस्य इत्यस्य वृद्धेर्निमित्तं वृद्धिनिमित्तम् इति षष्ठी तत्पुरुषः विग्रहः नोच्यते। किन्तु वृद्धेः निमित्तं यस्मिन् सोऽयं वृद्धिनिमित्तः इति बहुव्रीहिः विग्रहः बहुव्रीहि समासे विग्रहः उच्यते। किञ्च वृद्धेर्निमित्तमिति चेत् ककारः यकारः नकारो वा स्वीकर्तव्यः, अथवा यः कृत्स्नायाः वृद्धेर्निमित्तं तत् वृद्धिनिमित्तम्, अर्थात् त्रयाणाम् आकार ऐकार औकाराणां यत् निमित्तं तत् वृद्धिनिमित्तं। एवमर्थनिरूपणेन यावद्भार्यः तावद्भार्यः इत्यत्र च दोषः वार्यते। एवञ्च सर्वोभासः सर्वभासः इत्यत्र वृद्धिनिमित्तस्य च यावद्भार्यः तावद्भार्यः इत्यत्र वृद्धिनिमित्तस्य इत्यत्र वृद्धेर्निमित्तं इति समासं परित्यज्य वृद्धेः निमित्तं यस्मिन् सोऽयम् इति एवं विग्रहस्वीकारेण अत्र त्रयाणाम् आकार ऐकार औकाराणां यत् निमित्तं तत् वृद्धिनिमित्तमिति गृह्यते इति स्वीकारेण अत्र दोषः वार्यते। एवञ्च अतद्भावितपक्षेपि दोषः वार्यन्ते। एवं तद्भावितपक्षे दोषाणाम् अपरिहार्यत्वात् अतद्भावितपक्षे दोषाणाञ्च निवृत्तेः अतद्भावितपक्षः एव अङ्गीक्रियते। एवञ्च सारांशः कः अत्र इति चेत् वृद्धिरादेच् इत्येतत् संज्ञासूत्रं भवति। दीर्घाकार ऐकार औकाराणां वृद्धिसंज्ञा अनेन विधीयते। एवम् अस्याः संज्ञायाः विधिप्रदेशेषु सितिवृद्धिः परस्मैपदेषु इत्यादिषु तत्तद् वर्णोपस्थापनद्वारा प्रयोजनमपि सिद्ध्यति। वृद्धिः आत् ऐचिति पदत्रये वा वृद्धिः आदैचिति पदद्वये वा विभागे दोषो नास्ति। ऐचिति प्रत्याहारः ऐ औ इति दीर्घौ वर्णौ एव गृह्यते तप्रकरणात् तपरस्तत्कालस्य इति नियमात्। ऐजित्यत्र चोक्कुः इति सूत्रेण कुत्वेन चकारो न भवति। कुत्वार्थं पदसंज्ञा अपेक्षिता। अत्र पदसंज्ञां प्रबाध्य भसंज्ञा प्रवर्तते एकसंज्ञा नियमाधिकारात्। तथापि वेदे यथा उभयसंज्ञानि तद्वत् पाणिनीयस्यापि वेदतुल्यत्वात् क्वचित् पदसंज्ञापि प्रवर्तते। तेन संहितापाठे जस्तमपि सिद्ध्यति। एवं तद्भावित अतद्भावितपक्षयोः विचारं कृत्वा वृद्धिसंज्ञा वृद्धिरित्येवं विहितानाम् आदैचां भवति वा अविशेषेण सर्वेषां भवति वा इति विचारे अतद्भावितपक्षे दोषवारणात् अविशेषेण तद्भावितपक्षे दोषप्रदर्शनाच्च तत्र अविशेषेण आदैचां सर्वेषामपि वृद्धिसंज्ञा प्रवर्तते। यावन् रूपेण भाष्यकारेण वृद्धिरादैचिति सूत्रस्य प्रारंभे तत्र कुत्वं कस्मान्न भवति इत्याशङ्क्य अनन्तरं तद्भावित अतद्भावितपक्षयोः विचारं कृत्वा कुत्वविषये तावत् उभयसंज्ञान्यपि प्रवर्तन् छन्दांसि भवन्ति इति निर्णयेन एवं तद्भावित अतद्भावितपक्षयोः अतद्भावितपक्ष आश्रयणेन च सर्वे दोषाः तत्र निवारिताः वर्तन्ते।